Chapter 3, Sloka 30. मयि सर्वाणि कर्माणि, मयि सर्वाणि कर्माणि, मयि सर्वाणि कर्माणि संन्यस्याध्यात्मचेतसा, संन्यस्याध्यात्मचेतसा, संन्यस्याध्यात्मचेतसा। मयि सर्वाणि कर्माणि संन्यस्याध्यात्मचेतसा, मयि सर्वाणि कर्माणि संन्यस्याध्यात्मचेतसा, मयि सर्वाणि कर्माणि संन्यस्याध्यात्मचेतसा, मयि सर्वाणि कर्माणि संन्यस्याध्यात्मचेतसा, मयि सर्वाणि कर्माणि संन्यस्याध्यात्मचेतसा। निराशीर्निर्ममो भूत्वा, निराशीर्निर्ममो भूत्वा, निराशीर्निर्ममो भूत्वा युध्यस्व विगतज्वरः, युध्यस्व विगतज्वरः, युध्यस्व विगतज्वरः। निराशीर्निर्ममो भूत्वा युध्यस्व विगतज्वरः, निराशीर्निर्ममो भूत्वा युध्यस्व विगतज्वरः, निराशीर्निर्ममो भूत्वा युध्यस्व विगतज्वरः, निराशीर्निर्ममो भूत्वा युध्यस्व विगतज्वरः, निराशीर्निर्ममो भूत्वा युध्यस्व विगतज्वरः। मयि सर्वाणि कर्माणि संन्यस्याध्यात्मचेतसा, निराशीर्निर्ममो भूत्वा युध्यस्व विगतज्वरः। Please like and share this video, because you could be instrumental in helping someone around the world recite the Srimad Bhagavad Gita, thereby helping them to have a life of unending opulence, victory and prosperity. This is mentioned in chapter 18, Sloka 78. Yes, don't forget to buy my book, Leadership Can Be Child's Play. Namaste.